जगतोऽस्य वेङ्कटपतेर्विष्णोः परां प्रेयसी तद्वक्षस्थलनित्यवासरसिकां तत्क्षान्तिसंवर्धिनी पद्मालङ्कृतपाणिपल्लवयुगां पद्मासनस्थां श्रियम् वात्सल्यादिगुणोज्ज्वलां भगवती वन्दे जगन्मातरम्। पद्मावती पाहि अलमेल् मंगा पद्मनाभ प्रिया अलमेल् मंगा पद्मोद्भवा पाहि अलमेल् मंगा पद्मालया पाहि अलमेल् मंगा। नमस्तेस्तु महामाये श्रीपीठे सुरपूजिते शङ्खचक्र गदाहस्ते மகாலட்சுமி நமோஸ்துதே என்று அந்த பத்மாவதி தாயாரை சேவித்துக் கொண்டு இன்றைய வர்ணனையை தொடங்குகிறேன். பக்தர்களே, இதோ திருச்சானூரிலிருந்து நேரடி ஒளிபரப்பில் பத்மாவதி தாயாரினுடைய திருக்கல்யாண மகோத்சவத்தை சேவித்துக் கொண்டுள்ளோம். பாஞ்சராத்திர ஆகம விதிமுறைப்படி முதலில் சங்கல்ப மந்திரம், பின்பு சேன நாயக்கரான விஸ்வக்சேனனின் ஆராதனை, சுத்தி புண்ணியாக வாச்சனத்துடன் இந்த திருக்கல்யாண வைபவம் தொடங்க உள்ளது. இதோ பத்மாவதி தாயார் தங்க சிம்மாசனத்திலே காத்து கொண்டிருக்கிறாள் அந்த ஸ்ரீனிவாசனை கரம் பிடிப்பதற்காக. திருமாலின் ராம அவதார காலத்தில் வேதவதி என்ற திருமாலின் பக்தை ராமரை திருமணம் செய்ய விரும்பியதாகவும், ஆனால் ராமன் தான் இந்த அவதாரத்தில் ஏகபத்னி விரதத்தை பூண்டுள்ளமையால் அடுத்த வரும் கலியுகத்தில் தான் எடுக்கப் போகும் ஸ்ரீனிவாச அவதாரத்தில் இவனை ஏற்று மனம் முடிக்க வரம் கொடுத்ததாகவும் கூறுகிறார். பக்தர்களே, இதோ இந்த பத்மாவதி தாயாரை நாம் சேவிக்கலாம். இரு கரம் கூப்பி பூ மாலையால் மற்றும் துளசி மற்றும் நறுமண பொருட்களால் அலங்கரித்து கொண்டு அந்த பத்மாவதி தாயார் நமக்கெல்லாம் அற்புதமான காட்சியை தந்து கொண்டிருக்கிறார். திருச்சானூரில் வெங்கடாச்சலபதிக்கு ஒரு கோவில் இருந்தது. ஆனால் அந்த கோவில் மிகச் சிறியதாக இருந்ததால் எல்லா பூஜைகளையும் செய்ய முடியவில்லை என்பதற்காகவே சற்று தூரத்தில் மற்றொரு கோவில் கூட கட்டப்பட்டதாம். அங்கு மிக முக்கியமான 2 பூஜைகள் செய்யப்பட்டு வந்ததாக கூறப்படுகிறது. அப்படி அந்த பத்மாசனத்தில் தனது கைகளில் தாமரை ஏந்திருக்கும் பத்மாவதி தாயாரின் திருவுருவம் வணங்குவோரிடைய பக்தி பெருக்க ஏற்படுத்துவதாகவும், இத்திருத்தலத்தில் உள்ள ஸ்ரீ கிருஷ்ணர், பலராமர், சுந்தரராஜ சுவாமி, சூரிய நாராயண சுவாமி ஆகியோரின் விக்கிரகங்களும் மிகவும் அழகாக அமைக்கப்பட்டுள்ளது. பிராமணேஷ்வமிருதகம் ஹிதம் ஏன தேவாः பவித்ரேண ஆத்மானம் புடதே சதா தேன சஹஸ்ரதாரேண பாவமான்யः புனந்து மா प्राजापत्यं पवित्रं शतोद्यामगं हिरण्मयं तेन ब्रह्मविदो वयं पूतं ब्रह्म पुनीमहे इन्द्रः सुनीति सहमा पुनातु सोमस्वस्त्या वरुणः समीक्ष्य यमो राजा प्रमृणाभिः पुनातु मा जातवेदामोर्जयन्त्या पुनातु भूर्भुवः सुवः तच्छंयोरावृणीमहे गातुं यज्ञाय गातुं यज्ञपतये दैवी स्वस्तिरस्तु नः स्वस्तिर्मानुषेभ्यः ऊर्ध्वं जिगातु भेषजं शन्नो अस्तु द्विपदे शञ्चतुष्पदे ॐ शान्तिः शान्तिः शान्तिः.
उपदधातीत्युपादधाति तस्मात् सर्वान् ऋतून् अन्विति वायुः एति वरीवर्ति वृष्टिसनीरिति वृष्टिसनीः उपेति दधाति वृष्टिम् एव अवेति रुन्धे यत् एकधेत्येकाधा उपदध्यादित्युपदध्यात् एकं ऋतुं परिषेत् अनुपरिहारमित्यनुपरिहारं साधयति तस्मात् सर्वान् ऋतून् परिषति यत् प्राणभृत इति प्राणभृतः उपधायेत्युपाधाय वृष्टिसनीरिति वृष्टिसनीः उपदधातीत्युपादधाति तस्मात् वायुप्रच्युतेति वायुप्रच्युत आदिवः वृष्टिः ईयर्ते पशवः वै खलु वै पशवः नाना अव्रता इति नाना अव्रताः ते अपः एव अभीति समनस इति स मनसः यं कामयेत अपशुः स्यात् इति वयस्य आह तस्य उपधायेत्युपाधाय अपस्य आह उपेति दध्यात् ज्ञानमित्यसं ज्ञानम् एव अस्मै पशुभिरिति पशुभिः करोति अपशुः एव भवति यं कामयेत पशुमानिति पशुमान् स्यात् इति अपस्य आह तस्य उपधायेत्युपाधाय वयस्य आह उपेति दध्यात् संज्ञानमिति संज्ञानम् एव अस्मै पशुभिरिति पशुभिः करोति पशुमानिति पशुमान् एव भवति चतस्रः पुरस्तात् उपेति दधाति तस्मात् चत्वारः रूपाणि द्वे इति शुक्ले इति द्वे इति कृष्णे इति मूर्धन्वतीरिति मूर्धन्वतीः भवन्ति तस्मात् पुरस्तात् मूर्धा पञ्च दक्षिणायां श्रोण्याम् उपेति दधाति पञ्च उत्तरस्यामित्युत्तरस्यां तस्मात् पश्चात् वर्षीयान् पुरस्तात् प्रवण इति पुरस्तात् प्रवणः पशुः बस्तः वयः इति दक्षिणे अगंसे उपेति दधाति वृष्णिः वयः इति उत्तर इत्युत्तरे अगंसौ एव प्रतीति दधाति व्याघ्रः वयः इति दक्षिणे पक्षे उपेति दधाति सिंहः वयः इति उत्तर इत्युत्तरे पक्षयोः एव वीर्यं दधाति पुरुषः वयः इति मध्ये तस्मात् पुरुषः पशूनाम् अधिपतिरित्यधिपतिः इंद्र अग्नि इति इंद्र अग्नि अव्यथमानाम् इति स्वयमातृणामिति स्वयम् आतृणाम् उपेति दधाति इंद्राग्निभ्यामिति इंद्राग्निभ्याम् वै इमौ लोकौ विधृताविति विधृतौ अनयोः लोकयोः विधृत्या इति विधृत्यै अधृता इव वै एषा यत् मध्यमा क्षितिः अन्तरिक्षम् इव वै एषा इंद्र अग्नि इति इंद्र अग्नि इति आह इंद्राग्नि इति इंद्र अग्नि वै देवानाम् ओजो भृता वित्योजः भृतौ ओजसा एव एनाम् अन्तरिक्षे चिनुते धृत्यै स्वयमातृणामिति स्वयम् आतृणाम् उपेति दधाति अन्तरिक्षम् वै स्वयमातृण्येति स्वयम् आतृण्णा अन्तरिक्षम् एव उपेति धत्ते अश्वम् उपेति घ्रापयति प्राणमिति प्राणम् एव अस्यां दधाति अथो इति प्राजापत्य इति प्राजापत्यः वै अश्वः प्रजापतिनेति प्रजापतिना एव अग्निं छिनुते स्वयमातृण्येति स्वयम् आतृण्णा भवति प्राणानामिति प्राणानाम् उत्सृष्ट्या इत्युत्सृष्ट्यै अथो इति सुवर्गस्येति सुवहागस्य लोकस्य अनुख्यात्या इत्यनुख्यात्यै देवानां वै सुवर्गमिति सुवहागं लोकं यतां दिशः समिति अव्लीयन्ता ते एताः दिश्याः अपश्यन् ताः उपेति अदधता ताभिः वै ते दिशः अदृगंहन् यत् दिश्याः उपदधातीत्युपदधाति दिशां
विधृत्य इति विधृत्यै दश प्राणभृत इति प्राणभृतः पुरस्तात् उपेति दधाति न वा वै पुरुषे प्राणा इति प्राणाः नाभिः दशमी प्राणानिति प्राणान् एव पुरस्तात् धत्ते एतस्मात् पुरस्तात् प्राणा इति प्राणाः ज्योतिष्मतीम् उत्तमामित्युत्तमाम् उपेति दधाति तस्मात् प्राणानामिति प्राणानां वाक् ज्योतिः उत्तमेत्युत्तमा दशा उपेति दधाति दशा अक्षरेति दशा अक्षरा विराडिति विराट् विराडिति विराट् छन्दसा ज्योतिः ज्योतिः एव पुरस्तात् धत्ते तस्मात् पुरस्तात् ज्योतिः उपेति आस्महे छन्दागंसि पशुषु आजिम् अयुहूतान् बृहति उदिति अजयत् तस्मात् बार्हताः पशवः उच्यन्ते एमा छन्दः इति दक्षिणतः उपेति दधाति तस्मात् दक्षिणावृत इति दक्षिणा आवृतः मासाः पृथिवी छन्दः इति पश्चात् प्रतिष्ठित्या इति प्रतिस्थित्यै अग्निः देवता इति उत्तरत इत्युत्तरतः ओजः वै अग्निः ओजः एव उत्तरत इत्युत्तरतः धत्ते एतस्मात् उत्तरतोऽभिप्रयायीत्युत्तरतः अभिप्रयायी जयति षट्त्रिगंशतिति षट्त्रिगंशत् समिति पद्यन्ते षट्त्रिगंशदक्षरेति षट्त्रिगंशत् अक्षरा बृहति बार्हताः पशवः बृहत्या एव अस्मै पशून् अवेति रुन्धे बृहति छन्दसाम् स्वराज्यमिति स्वराज्यं परीति इयाया यस्य एताः उपधीयन्त इत्युपाधीयन्ते गच्छति स्वराज्यमिति स्वराज्यम् सप्ताबालखिल्या इति बालाखिल्याः पुरस्तात् उपेति दधाति सप्ता पश्चात् सप्ता वै शीर्षण्याः प्राणा इति प्राणाः द्वौ अवा अञ्चौ प्राणानामिति प्राणानां सवीर्यत्वायेति सवीर्यात्वाय मूर्धा असीराट् इति पुरस्तात् उपेति दधाति यन्त्रीराट् इति पश्चात् प्राणानिति प्राणान् एव अस्मै समीचः दधाति देवाः वै यत् यज्ञे अकुर्वत तत् असुराः अकुर्वत ते देवाः एताः अक्ष्णया स्तोमीया इत्यक्ष्णया स्तोमीयाः अपश्यन् ताः अन्यथा अनूच्येत्यनु उच्य अन्यथा उपेति अदधता तत् असुराः न अन्वपायन्नित्यनो अवायन् ततः देवाः अभवन् परेति असुराः यत् अक्ष्णया स्तोमीया इत्यक्ष्णया स्तोमीयाः अन्यथा अनूच्येत्यनु उच्य अन्यथा उपदधातीत्युपादधाति भ्रातृव्याभिभूत्या इति भ्रातृव्या अभिभूत्यै भवति आत्मना अपरेति अस्या भ्रातृव्यः भवति आशुः त्रिवृदिति त्रिवृत इति पुरस्तात् उपेति दधाति यज्ञमुखमिति यज्ञमुखं वै त्रिवृदिति त्रिवृत यज्ञमुखमिति यज्ञमुखम् एव पुरस्तात् वीति यातयति व्योमेति वि ओमा सप्तदश इति सप्तदशः इति दक्षिणतः अन्नं वै व्योमेति वि ओमा अन्नं सप्तदश इति सप्तदशः अन्नम् एव दक्षिणतः धत्ते तस्मात् दक्षिणेन अन्नम् अद्यते धरुणः एकविगंश इत्येकविगंशः इति पश्चात् प्रतिष्ठेति प्रतिष्ठा वै एकविगंश इत्येकविगंशः प्रतिष्ठित्या इति प्रतिस्थित्यै भान्तः पञ्चदश इति पञ्चदशः इति उत्तरत इत्युत्तरतः ओजः वै भान्तः ओजः पञ्चदश इति पञ्चदशः ओजः एव उत्तरत इत्युत्तरतः धत्ते एतस्मात् उत्तरतोऽभिप्रयायीत्युत्तरतः अभिप्रयायी जयति प्रतूर्तिरिति प्रतूर्तिः अष्टादश इत्यष्टादशः इति पुरस्तात् उपेति दधाति द्वौ त्रिवृताविति त्रिवृतौ अभिपूर्वमित्यभिपूर्वं यज्ञमुख इति यज्ञमुखे वीति यातयति अभिवर्त इत्यभिवर्तः सविगंश इति स विगंशः इति दक्षिणतः अन्नं वै
अभिवर्त इत्यभिवर्तः अन्नं सविगुंश इति सा विगुंशः अन्नम् एव दक्षिणतः धत्ते तस्मात् दक्षिणेन अन्नम् अद्यते एवर्चः द्वाविगुंशः इति पश्चात् यत् विगुंशतिः द्वे इति तेन विराजाविति विराजौ यत् द्वे इति प्रतिष्ठेति प्रतिष्ठा तेन विराजोरिति विराजो ओहो एव अभिपूर्वमित्यभिपूर्वम् अन्नाद्य इत्यन्न अद्य प्रतीति तिष्ठति तपः नवदश इति नवदशः इति उत्तरत इत्युत तरतः तस्मात् सव्यः हस्तयोः तपस्वितर इति तपस्वीतरः योनिः चतुर्विगुंश इति चतुर्विगुंशः इति पुरस्तात् उपेति दधाति चतुर्विगुंशत्यक्षरेति चतुर्विगुंशति अक्षर गायत्री गायत्री यज्ञमुखमिति यज्ञामुखम् यज्ञमुखमिति यज्ञामुखम् एव पुरस्तात् वीति यातयति गर्भाः पञ्चविगुंश इति पञ्चविगुंशः इति दक्षिणतः अन्नं वै गर्भाः अन्नं पञ्चविगुंश इति पञ्चविगुंशः अन्नम् एव दक्षिणतः धत्ते तस्मात् दक्षिणेन अन्नम् अद्यते ओजः त्रिनव इति त्रिनवः इति पश्चात् इमे वै लोकाः त्रिनव इति त्रिनवः एषु एव लोकेषु प्रतीति तिष्ठति सम्भरन इति सम्भरनः त्रयो विगुंश इति त्रयः विगुंशः इति उत्तरत इत्युत तरतः तस्मात् सव्यः हस्तयोः सम्भार्यतर इति सम्भार्यतरः कर्तुः एकत्रिगुंश इत्येका त्रिगुंशः इति पुरस्तात् उपेति दधाति वाक् वै कर्तुः यज्ञमुखमिति यज्ञामुखम् वाक् यज्ञमुखमिति यज्ञामुखम् एव पुरस्तात् वीति यातयति बर्धस्य विष्टपम् चतुस्त्रिगुंश इति चतुस्त्रिगुंशः इति दक्षिणतः असौ वै आदित्यः बर्धस्य विष्टपम् ब्रह्मवर्चसमिति ब्रह्मवर्चसम् एव दक्षिणतः धत्ते एतस्मात् दक्षिणः अर्धः ब्रह्मवर्चसितर इति ब्रह्मवर्चसीतरः प्रतिष्ठेति प्रतिष्ठा त्रयस्त्रिगुंश इति त्रयः त्रिगुंशः इति पश्चात् प्रतिष्ठित्या इति प्रतिष्ठित्य एनाकः षट्त्रिगुंश इति षट् त्रिगुंशः इति उत्तरत इत्युत तरतः सुवर्ग इति सुवहागः वै लोकः नाकः सुवर्गस्येति सुवहागस्य लोकस्य समष्ट्या इति समष्ट्यै अग्नेः भागः असि इति पुरस्तात् उपेति दधाति यज्ञमुखमिति यज्ञामुखम् वै अग्निः यज्ञमुखमिति यज्ञामुखम् दीक्षा यज्ञमुखमिति यज्ञामुखम् ब्रह्मा यज्ञमुखमिति यज्ञामुखम् त्रिवृदिति त्रिवृत् यज्ञमुखमिति यज्ञामुखम् एव पुरस्तात् वीति यातयते नृचक्षसामिति नृचक्षसाम् भागः असि इति दक्षिणतः शुश्रुवागुंसः वै नृचक्षस इति नृचक्षसः अन्नम् धाता जाताय एव अस्मै अन्नम् अपीति दधाति तस्मात् जातः अन्नम् अत्ति जनित्रं स्मृतं सप्तदश इति सप्तादशः स्तोमः इति आह अन्नं वै जनित्रम् अन्नं सप्तदश इति सप्तादशः अन्नम् एव दक्षिणतः धत्ते तस्मात् दक्षिणेन अन्नम् अद्यते मित्रस्य भागः असि इति पश्चात् प्राण इति प्राणः वै मित्रः अपान इत्यपानः वरुणः प्राणापानाविति प्राण अपानौ एव अस्मिन् दधाति दिवः वृष्टिः वाताः स्मृताः एकविगुंश इत्येका विगुंशः स्तोमः इति आह प्रतिष्ठेति प्रतिष्ठा वै एकविगुंश इत्येका विगुंशः प्रतिष्ठित्या इति प्रतिष्ठित्यै इन्द्रस्य भागः असि इति उत्तरत इत्युत तरतः ओजः वै इन्द्रः ओजः विष्णुः ओजः क्षत्रम् ओजः पञ्चदश इति पञ्चदशः ओजः एव उत्तरत इत्युत तरतः धत्ते तस्मात् उत्तरतोऽभिप्रयायीत्युत्तरतः अभिप्रयायी जयति वसूनां भागः असि इति पुरस्तात् उपेति दधाति यज्ञमुखमिति यज्ञामुखम् वै वसवः यज्ञमुखमिति यज्ञामुखम् रुद्राः यज्ञमुखमिति यज्ञामुखम् चतुर्विगुंश इति चतुर्विगुंशः यज्ञमुखमिति यज्ञामुखम्
एव पुरस्तात् वीति यातयति आदित्यानां भागः असि इति दक्षिणतः अन्नं वै आदित्याः अन्नं मरुतः अन्नं गर्भाः अन्नं पञ्चविंश इति पञ्चविंशः अन्नम् एव दक्षिणतः धत्ते तस्मात् दक्षिणेन अन्नम् अद्यते अदित्यै भागः असि इति पश्चात् प्रतिष्ठेति प्रतिष्ठा वै अदितिः प्रतिष्ठेति प्रतिष्ठा पूषा प्रतिष्ठेति प्रतिष्ठा त्रिनव इति त्रिनवः प्रतिष्ठित्या इति प्रतिष्ठित्यै देवस्य सवितुः भागः असि इति उत्तरत इत्युत्तरतः ब्रह्मा वै देवः सविता ब्रह्मा बृहस्पतिः ब्रह्मा चतुष्टोम इति चतुः स्तोमः ब्रह्मवर्चसमिति ब्रह्मवर्चसम् एव उत्तरत इत्युत्तरतः धत्ते तस्मात् उत्तर इत्युत्तरः अर्धः ब्रह्मवर्चसितर इति ब्रह्मवर्चसी तरः सावित्रवतीति सावित्रवती भवति प्रसूत्या इति प्रसूत्यै तस्मात् ब्राह्मणानाम् उदीची सनिः प्रसूतेति प्रसूता धर्त्रः चतुष्टोम इति चतुः स्तोमः इति पुरस्तात् उपेति दधाति यज्ञमुखमिति यज्ञामुखं वै धर्त्रः यज्ञमुखमिति यज्ञामुखं चतुष्टोम इति चतुः स्तोमः यज्ञमुखमिति यज्ञामुखम् एव पुरस्तात् वीति यातयति यावानां भागः असि इति दक्षिणतः मासा आह वै यावा आह अर्धमासा इत्यर्धमासाः अयावाः तस्मात् दक्षिणावृत इति दक्षिणा आवृतः मासा आह अन्नं वै यावा आह अन्नं प्रजा इति प्राजाः अन्नम् एव दक्षिणतः धत्ते तस्मात् दक्षिणेन अन्नम् अद्यते ऋभूणां भागः असि इति पश्चात् प्रतिष्ठित्या इति प्रतिष्ठित्यै विवर्त इति विवर्तः अष्टाचत्वारिंश इत्यष्टाचत्वारिंशः इति उत्तरत इत्युत्तरतः अनयोः लोकयोः सवीर्यत्वायेति सवीर्यात्वाया तस्मात् इमौ लोकौ समावद्वीर्याविति समावत् वीर्यौ यस्या मुख्यवतीरिति मुख्यावतीः पुरस्तात् उपधीयन्त इत्युपाधीयन्ते मुख्यः एव भवति यस्या अन्नवतीरित्यन्नवतीः दक्षिणतः अत्ति अन्नम् एति अस्या अन्नाद इत्यन्न अधः जायते यस्या प्रतिष्ठावतीरिति प्रतिष्ठावतीः पश्चात् प्रतीति एव तिष्ठति यस्या ओजस्वतीः उत्तरत इत्युत्तरतः ओजस्वी एव भवति एति अस्या ओजस्वी जायते अर्कः वै एषः यत् अग्निः तस्य एतत् एव स्तोत्रम् एतत् शस्त्रम् यत् एषा विधेति विधा यस्या मुख्यवतीरिति मुख्यावतीः पुरस्तात् उपधीयन्त इत्युपाधीयन्ते मुख्यः एव भवति एति अस्या मुख्यः जायते यस्या अन्नवतीरित्यन्नवतीः दक्षिणतः अत्ति अन्नम् एति अस्या अन्नाद इत्यन्न अधः जायते यस्या प्रतिष्ठावतीरिति प्रतिष्ठावतीः पश्चात् प्रतीति एव तिष्ठति यस्या ओजस्वतीः उत्तरत इत्युत्तरतः ओजस्वी एव भवति एति अस्या ओजस्वी जायते अर्कः वै एषः यत् अग्निः तस्य एतत् एव स्तोत्रम् एतत् शस्त्रम् यत् एषा विधेति विधा विधीयत इति विधीयते अर्के एव तत् अर्क्यम् अनुवीति धीयते अत्ति अन्नम् एति अस्या अन्नाद इत्यन्न अधः जायते यस्या एषा विधेति विधा विधीयत इति विधीयते यः उ च एनाम् एवं वेदा सृष्टिः उपेति दधाति यथा सृष्टमिति यथा सृष्टम् एव अवेति रुन्धे न वै इदं दिवा नानक्तम् आसीत् अव्यावृत्तमित्यवि आवृत्तम् ते देवाः एताः व्युष्टिरिति वि उष्टिः अपश्यन् ताः उपेति अदधता ताभिः वै ते सुवर्गमिति सुवहागम्
लोकम् आयन् ताः उपेति अदधता ततः वै इदं वीति औच्छत् यस्य एताः उपधीयन्त इत्युपाधीयन्ते एवीति एव अस्मै उच्छति अथो इति तमः एव अपेति हते अग्ने जातान् प्रेति नुदानः सपत्नान् इति पुरस्तात् उपेति दधाति जातान् एव भ्रातृव्यान् प्रेति नुदते सहसा जातान् इति पश्चात् जनिष्यमाणान् एव प्रतीति नुदते चतुश्चत्वारिगंश इति चतुः चत्वारिगंशः स्तोमः इति दक्षिणतः ब्रह्मवर्चसमिति ब्रह्मवर्चसं वै चतुश्चत्वारिगंश इति चतुः चत्वारिगंशः ब्रह्मवर्चसमिति ब्रह्मवर्चसम् एव दक्षिणतः धत्ते तस्मात् दक्षिणः अर्धः ब्रह्मवर्चसितर इति ब्रह्मवर्चसीतरः षोडशः स्तोमः इति उत्तरत इत्युत तरतः ओजः वै षोडशः ओजः एव उत्तरत इत्युत तरतः धत्ते तस्मात् उत्तरतोऽभिप्रयायीत्युत्तरतः अभिप्रयायी जयति वज्रः वै चतुश्चत्वारिगंश इति चतुः चत्वारिगंशः वज्रः षोडशः यत् एते इति इष्टके इति उपदधातीत्युपदधाति जातान् च एव जनिष्यमानान् च भ्रातृव्यान् प्रणुद्येति प्रानुद्या वज्रम् अनुप्रेति हरति स्तृत्यै पुरीशवतीमिति पुरीशावती मध्ये उपेति दधाति पुरीशं वै मध्यम् आत्मनः सात्मानमिति सा आत्मानम् एव अग्निं छिनुते सात्मेति सा आत्मा अमुष्मिन् लोके भवति यः एवं वेद एताः वै असपत्नाः नाम इष्टकाः यस्य एताः उपधीयन्त इत्युपाधीयन्ते एन अस्य सपत्नः भवति पशुः वै एषः यत् अग्निः विराज इति वीराजः उत्तमायामित्युत तमायां चित्याम् उपेति दधाति विराजमिति वीराजम् एव उत्तमामित्युत तमां पशुषु दधाति तस्मात् पशुमानिति पशुमान् उत्तमामित्युत तमां वाचं वदति दश दशेति दश दश उपेति दधाति सवीर्यत्वायेति सवीर्यात्वाया अक्ष्णया उपेति दधाति तस्मात् अक्ष्णया पशवः अङ्गानि प्रेति हरन्ति प्रतिष्ठित्या इति प्रतिस्थित्यै यानि वै छन्दागंसि सुवर्ग्यानीति सुवहाग्यानि आसन् तैः देवाः सुवर्गमिति सुवहागं लोकम् आयन् तेन ऋषयः अश्राम्यन् ते तपः अतप्यन्त तानि तपसा अपश्यन् तेभ्यः एताः इष्टकाः निरिति अमिमता एवः छन्दः वरिवः छन्दः इति ताः उपेति अदधता ताभिः वै ते सुवर्गमिति सुवहागं लोकम् आयन् यत् एताः इष्टकाः उपदधातीत्युपदधाति यानि एव छन्दागंसि सुवर्ग्यानीति सुवहाग्यानि तैः एव यजमानः सुवर्गमिति सुवहागं लोकम् एति यज्ञेन वै प्रजापतिरिति प्रजापतिः प्रजा इति प्राजाः असृजत ताः स्तोमभागैरिति स्तोमभागैः एव असृजत यत् स्तोमभागा इति स्तोमभागाः उपदधातीत्युपदधाति प्रजा इति प्राजाः एव तत् यजमानः सृजते बृहस्पतिः वै एतत् यज्ञस्य तेजः समिति अभरत् यत् स्तोमभागा इति स्तोमभागाः यत् स्तोमभागा इति स्तोमभागाः उपदधातीत्युपदधाति स तेजसमिति सा तेजसम् एव अग्निं छिनुते बृहस्पतिः वै एतां यज्ञस्य प्रतिष्ठामिति प्रतिष्ठाम् अपश्यत् यत् स्तोमभागा इति स्तोमभागाः यत् स्तोमभागा इति स्तोमभागाः उपदधातीत्युपदधाति यज्ञस्य प्रतिष्ठित्या इति प्रतिस्थित्यै सप्त सप्तेति सप्त सप्त उपेति दधाति सवीर्यत्वायेति सवीर्यात्वाया तिस्रः मध्ये प्रतिष्ठित्या इति प्रतिस्थित्यै रश्मिः इति एव आदित्यम् असृजत प्रेतिरिति प्र इतिः इति धर्मम् अन्वितिरित्यनु इतिः इति दिवम्
सन्धिरिति सन्धिः इति अन्तरिक्षं प्रतिधिरिति प्रतिधिः इति पृथिवीं विष्टम्भ इति विस्तम्भः इति वृष्टिं प्रवेति प्रावा इति अहः अनुवेत्यनुवा इति रात्रिं उषिक इति वसून् प्रकेत इति प्राकेतः इति रुद्रान् सुदीतिरिति सुदीतिः इति आदित्यान् भोजः इति पितॄन् तन्तुः इति प्रजा इति प्राजाः पृतनाशात् इति पशून् रेवत् इति ओषधीः अभिजिजित्यभिजित् असि युक्तग्रावेति युक्ता ग्रावा इन्द्राय त्वा इन्द्रं जिन्वा इति एव दक्षिणतः वज्रं परीति औहत् अभिजित्य इत्यभिजित्य ईताः प्रजा इति प्राजाः अपप्राणा इत्यपप्राणाः असृजत तासु अधिपतिरित्यधिपतिः असि इति एव प्राणमिति प्राणम् अदधात् यन्ता इति अपानमित्यपानम् सगंसत्प इति संसत्पः इति चक्षुः वयोधा इति वयधाः इति श्रोत्रम् ताः प्रजा इति प्राजाः प्राणतीरिति प्राणतीः अपानतीरित्यपानतीः पश्यन्तीः शृण्वतीः न मिथुनी अभवन् तासु त्रिवृतिति त्रिवृत असि इति एव मिथुनम् अदधात् ताः प्रजा इति प्राजाः मिथुनी भवन्तीः न प्रेति अजायन्त ताः सगंरोह इति संरोहः असि नीरोह इति निहिरोहः असि इति एव प्रेति अजनयत् ताः प्रजा इति प्राजाः प्रजाता इति प्राजाताः न प्रतीति अतिष्ठन् ताः वसुकः असि वेषष्टिरिति वेषाष्टिः असि वस्यष्टिः असि इति एव येषु लोकेषु प्रतीति अस्थापयत् यत् आह वसुकः असि वेषष्टिरिति वेषाष्टिः असि वस्यष्टिः असि इति प्रजा इति प्राजाः एव प्रजाता इति प्राजाताः येषु लोकेषु प्रतीति स्थापयति सात्मेति सा आत्मा अंतरिक्षं रोहति स प्राण इति सा प्राणः अमुष्मिन् लोके प्रतीति तिष्ठति अव्यर्धुक इत्यवि अर्धुकः प्राणापानाभ्यामिति प्राण अपानाभ्यां भवति यः एवं वेद नाकसद्भिरिति नाकसद्भिः वै देवाः सुवर्गमिति सुवहागं लोकम् आयन् तत् नाकसदामिति नाकासदाम् नाकसत्वमिति नाकसत् त्वं यत् नाकसद इति नाकासदः उपदधातीत्युपादधाति नाकसद्भिरिति नाकसद्भिः एव तत् यजमानः सुवर्गमिति सुवहागं लोकम् एति सुवर्ग इति सुवहागः वै लोकः नाकः यस्य एताः उपधीयन्त इत्युपाधीयन्ते एना अस्मै अकं भवति यजमानायतनमिति यजमान आयतनं वै नाकसद इति नाकासदः यत् नाकसद इति नाकासदः उपदधातीत्युपादधाति आयतनमित्य आयतनम् एव तत् यजमानः कुरुते पृष्ठानां वै एतत् तेजः संभृतमिति संभृतम् यत् नाकसद इति नाकासदः यत् नाकसद इति नाकासदः उपदधातीत्युपादधाति पृष्ठानाम् एव तेजः अवेति रुन्धे पञ्चचोडा इति पञ्चचोडा आह उपेति दधाति अप्सरसः एव एनम् एताः भूताः अमुष्मिन् लोके उपेति शेरे अथो इति तनूपाणीरिति तनूपाणीः एव एताः यजमानस्यायं द्विष्यात् तम् उपदधदित्युपादधत् ध्यायेत् एताभ्यः एव एनम् देवताभ्यः एति वृष्यति उत्तर इत्युत्तराः नाकसद्भ्य इति नाकसद्भ्यः उपेति दधाति यथा आजायाम् आनीयेत्य आनीय गृहेषु निषादयतीति निषादयति तादृक् एव तत् उपदधातीत्युपादधाति पृष्ठानाम् एव तेजः अवेति रुन्धे पञ्चचोडा इति पञ्चचोडा आह उपेति दधाति अप्सरसः एव एनम् एताः भूताः अमुष्मिन् लोके उपेति शेरे अथो इति तनूपानीरिति तनूपानीः एव एताः यजमानस्यायं विष्यात् तम् उपदधदित्युपादधत् ध्यायेत् एताभ्यः एव एनम् देवताभ्यः एति वृष्यति ताजक आर्तिम् एति ऋच्छति उत्तरा इत्युत्तराः
नाकसद्भ्य इति नाकसद्भ्यः उपेति दधाति यथा आजायाम् आनीयेत्य आनीय गृहेषु निषादयतीति निषादयति तादृक् एव तत् पश्चात् प्राचीम् उत्तमामित्युत्तमाम् उपेति दधाति तस्मात् पश्चात् प्राची पत्नी अन्विति आस्ते स्वयमातृन्नामिति स्वयम् आतृन्नां च विकर्णीमिति विकर्णीं च उत्तमे इत्युत्तमे उपेति दधाति प्राण इति प्राणः वै स्वयमातृन्नेति स्वयम् आतृन्ना आयुः विकर्णीति विकर्णी प्राणमिति प्राणं च एव आयुः च प्राणानामिति प्राणानाम् उत्तमाविद्युत्तमौ धत्ते एतस्मात् प्राण इति प्राणः च आयुः च प्राणानामिति प्राणानाम् उत्तमाविद्युत्तमौ न अन्याम् उत्तरामित्युत्तराम् इष्टकाम् उपेति दध्यात् यत् अन्याम् उत्तरामित्युत्तराम् इष्टकाम् उपदध्यादित्युपादध्यात् पशूनाम् च यजमानस्य च प्राणमिति प्राणं च आयुः च अपीति दध्यात् तस्मात् न अन्यात् उत्तरेत्युत्तरा इष्टका उपधेयेत्युपाधेया स्वयमातृन्नामिति स्वयम् आतृन्नाम् उपेति दधाति असौ वै स्वयमातृन्नेति स्वयम् आतृन्ना अमुम् एव उपेति धत्ते अश्वम् उपेति घ्रापयति प्राणमिति प्राणम् एव अस्याम् दधाति अथो इति प्राजापत्य इति प्राजापत्यः वै अश्वः प्रजापतिनेति प्रजापतिना एव अग्निं छिनुते स्वयमातृन्नेति स्वयम् आतृन्ना भवति प्राणानामिति प्राणानाम् उत्सृष्ट्या इत्युत्सृष्ट्यै अथो इति स्वर्गस्येति सुभागस्य लोकस्य अनुख्यात्या इत्यनुख्यात्यै एषा वै देवानां विक्रान्तिरिति विक्रान्तिः यत् विकर्णीति विकर्णी यत् विकर्णीमिति विकर्णीम् उपदधातीत्युपदधाति देवानाम् एव विक्रान्तिमिति विक्रान्तिम् अनुवीति क्रमते उत्तरत इत्युत्तरतः उपेति दधाति तस्मात् उत्तरत उपचार इत्युत्तरतः उपचारः अग्निः वायुमतीति वायुमती भवति समिध्या इति समिध्यै माधवायत्वा उपयामग्रेः दोषे शुक्रायत्वापयामग्रेः दोषे शुचायत्वा उपयामग्रेः दोषे नभसे त्वापयामग्रेः दोषे नभस्यायत्वा उपयामग्रेः दोषेष त्वापयामग्रेः दोष्योज्यत्वा उपयामग्रेः दोषि सहस त्वापयामग्रेः दोषि सहस्यायत्वा उपयामग्रेः दोषि तपस त्वापयामग्रेः दोषि तपस्यायत्वा उपयामग्रेः दोष्यग्रहसस्पदयत्वा इन्द्राग्ने आगर्गशुदङ्गेर्भिर्नभोवरेण्यम् अश्यपादन्धियशिता उपयामग्रेः दोषेन्द्राग्निभ्यामिन्द्राग्निभ्यां त्वेषते योनिरिन्द्राग्निभ्यां त्वा आघाय अग्निमिन्धते स्तृणन्ते बर्हिरानुषक् येषामिन्द्रो युवासखाः उपयामग्रेः दोस्यग्नेन्द्राभ्यां त्वेषते योनिरग्नेन्द्राभ्यां त्वा ओमाः सश्चर्षणे धृतो विश्वे देवास आगता दास्वाग्सो दासुषस्सुतम् उपयामग्रेः दोषि विश्वेभ्यस्त्वा देवेभ्यः येषते योनिर्विश्वेभ्यस्त्वा देवेभ्यः विश्वे देवास आगतशृणुतामयमग्हवम् येदं बर्हिर्निषेधत उपयामग्रेः दोषि विश्वेभ्यस्त्वा देवेभ्यः येषते योनिर्विश्वेभ्यस्त्वा देवेभ्यः
इन्द्रामरुत्व इह पाहि सोम यथा सार्याते अपेपत्सुतस्य तव प्रणेहते तव शोरशर्मन्नावे वासन्ति कवयस्व यज्ञाः उपयामग्रेहे तोसेन्द्रायत्वा मरुत्वात येषते योनिरिन्द्रायत्वा मरुत्वाते मरुत्वन्तं वृषभं वा वृधा नमकवारिन्दिव्यज्ञसाशमिन्द्रम् विश्वासाहमवसे नूतनायोग्रज्ञसाहोदामिह तज्ञो वेमा उपयामगृहे तोसेन्द्रायत्वा मरुत्वात येषते योनिरिन्द्रायत्वा मरुत्वात् उपयामगृहे तोऽसि मरुता ओजसे त्वा सजोषाः इन्द्रसगनो मरुद्भ्यः सोमं व्यववृत्रः शोरविद्वान् जहि शत्रो ज्ञरपमृधो नुतस्वाधा भयं कृणहि विश्वतोः नः उपयामगृहे तोऽसीन्द्रायत्वा मरुत्वात येषते योनिरिन्द्रायत्वा मरुत्वात् महा इन्द्रो नृपदाचर्षटिप्रा उदद्विबर्हा अमिनः सहोभिः अस्मद्यग्वा वृद्धे वीर्यायोरुः पृथः सुकृतः कर्तृभर्भूत् उपयामगृहे तोऽसि महेन्द्राय त्वेषते योनिर्महेन्द्रायत्वा महा इन्द्राय ओजसा पर्जन्यो वृष्टिमा इव स्तोमेर्वत्सस्य वावृधे उपयामगृहे तोऽसि महेन्द्राय त्वेषते योनिर्महेन्द्रायत्वा कदाचन स्तरेरसिनेन्द्रसश्चसि दासुषे उपोपेन्नमघवन्भूय इन्नुते दानं देवस्य पृच्छत आदित्येभ्यस्त्वा कदाचन प्रयुज्यस्युभे निपासि जन्मने तुरेयादित्यसवानन्द इन्द्रियमातस्था अमृतं दिव्यादित्येभ्यस्त्वा यज्ञा देवानां प्रत्येते सुम्नमादित्यासो भवता मृळयन्तः आवोर्वाचेः सोमतर्वावृत्यादग्रहोश्चद्यावारिभो वित्तरासादादित्येभ्यस्त्वा विवस्वाम् आदित्यैषते सोमपेथस्तस्मिन् मत्स्वा श्रदस्मै नरो वचसे दधातनयदाशीर्दा दम्पाते वाममश्नुतः पुमान् पुत्रो जायते विन्दते वस्पथा विश्वाः रपयेधते गृहे वाममद्य सावितर्वाममुष्व दिवे दिवे वाममस्मभ्यग्सावीः वामस्य हि क्षयस्य देवभूरेरया धिया वामभाजस्यामा उपयामगृहे तोऽसि सावित्रोऽसि च नोधाश्च नो मयि देहि जिन्वायज्ञं जिन्वायज्ञपाद्यं भगाय सवित्रे त्वा उपयामगृहे तोऽसि सुशर्मासि सुप्रतिष्ठानो बृहदुक्षाय नमः विश्वेभ्यस्त्वा देवेभ्य एषते योनिर्विश्वेभ्यस्त्वा देवेभ्यः उपयामगृहे तोऽसि बृहस्पते सुतस्य ते देवसोमा इन्द इन्द्रियावतः पत्न्येवतो ग्रहां हृध्यासम्
अहं परस्तादहमवस्ताद्यदन्तरिक्षं तदो मे पिता सा अहग्नसूर्यमभयतो ददर्शाकं देवानां परमं गुहायत् अग्ने वाक्पत्ने सजोर्देवेन त्वष्ट्रा सोमं पिबस्वाहा प्रजापतिर्वृषासिरेतो धारेतो मयि देहि प्रजापतेस्ते वृष्णोः रेतो धसो रेतो धामशीय उपयामगृहीतोऽसि हरिरसि हार्यो जनो हरिभ्यां त्वा हर्यो अर्धानास्ता सहसो मा इन्द्राय यस्ते देवसोमा स्वषडर्भक्षो योगोसनेः तस्याद इष्टय जुषस्तुतस्तोमस्य सस्तोक्थस्योपाहोत उपाहोतस्य भक्षयामि योक्षाहि केशिना हरे वृषाणा कक्ष्यप्रा अथान इन्द्र सोमपा सौंदर्य लक्ष्मी नमस्तेस्तु सर्व अलंकार शोभिते रूपम தேகி ஸ்ரீயம் தேகி சர்வ காமாம்ச தேகிமே என்று அந்த பத்மாவதி தாயாரினுடைய திரு கல்யாணத்தில் இதோ இப்போது தாயாருக்கு சமர்ப்பிக்க இருக்கும் திருமாங்கல்யத்துக்கு மஞ்சள் நீரில் சுத்தி பண்ணி ஷோடச உபச்சாரங்கள் செய்து கொண்டிருக்கிறார் அர்ச்சகர் சுவாமி. பக்தர்களே, சர்வே ஜனஹா காஞ்சனம் ஆஸ்ரயந்தி என்பது ஒரு பிரசித்தியமான வடமொழி அல்லவா, பழமொழி. அதாவது பூலோக வாசிகள் அனைவருமே பொன்னை தனத்தை நாடுகிறார்கள். அந்த தனத்தை வாரி வழங்குபவள் ஸ்ரீ மகாலட்சுமி தாயார். அஷ்ட ஐஸ்வர்ய அவாப்னோதி குபேரயு பூதலே, அதாவது தாயாரின் கடைக்கண் பார்வை ஒன்றே போதும் நமக்கு எல்லையற்ற செல்வம் வாரி வழங்கும். இதைத்தான் லக்ஷ்மி கடாட்சம் என்பார்கள். தேவியின் திரு கண்கள் எந்தெந்த திசையில் திரும்புகிறதோ அங்கெல்லாம் செல்வம் பொழியுமாம். ஒரு உதாரணம், இது துவாபர யுகத்தில் ஸ்ரீ கிருஷ்ணரின் பாலிய கால சிநேகிதரான குசேலன் என்கிற சுதாமான் அவரது மனைவியின் வேண்டுகொள்ளுதல் படி தனது சிநேகிதரான கிருஷ்ணரிடம் உதவி கேட்க துவாரகைக்கு செல்கிறார் அல்லவா. அங்கே கண்ணன் தனது உயிருக்கு உயிரான நண்பனை உபசரித்து ஆசனத்தில் அமர்த்தி பாத பூஜை செய்கிறார். கண்ணனின் விழி அசைவில் குசேலரின் நிலையை புரிந்து கொண்ட அவளது திவ்ய மகிழ்ச்சியான ஸ்ரீ ருக்மிணி தேவி குசேலரை தனது அருள் விழிகளால் நோக்க அக்கணமே குசேலரின் தரித்திரம் தொலைந்து போய் குசேலர் குபேரன் ஆனதால் ஸ்ரீமத் பாகவதம் நமக்கு தெரிவிக்கிறது. பக்தர்களே, ருக்மிணி தேவி ஸ்ரீ மகாலட்சுமியின் அவதாரம் அல்லவா. அந்த ஸ்ரீ மகாலட்சுமி அவதாரமே இந்த கலியுகத்தில் ஸ்ரீனிவாசன் பெருமாளின் பிராணேஸ்வரியாக, ஸ்ரீ அலர்மேலு தாயாராக, ஸ்ரீ பத்மாவதி தேவியாக இதோ இந்த திருச்சானூரில் தனியாட்சி செய்கிறாள். அந்த தாயாரின் அருள் விழிகள் நம்மீது ஒரு க்ஷணம் விழுந்தாலே போதும், நமது குறைகள் அனைத்தும் தீர்ந்துவிடும் அல்லவா. வரும் தரும் ஸ்ரீ மகாலட்சுமி இவள். அஞ்ஞான இருள் நீக்கும் ஒளியான மகாலட்சுமி இவள். அகில உலகத்தையும் ஆளுகின்ற ஆனந்த மகாலட்சுமி இவள். ஆனந்த நிலை வாசலில் திருமார்பில் அமர்ந்திருக்கும் தேவி இவள். அப்படிப்பட்ட அந்த பத்மாவதி தாயாரினுடைய திருக்கல்யாண மகோத்சவத்திலே இப்போது நாம் செவித்து கொண்டிருப்பது மாங்கல்ய தாரணம். பக்தர்களே, இதோ அந்த பத்மாவதி தாயாரை நாமும் கூட சேவிக்கலாம். சர்வ மங்கள மாங்கல்யே சிவே சர்வார்த்த சாதகே சரண்யே திரையம்பகே தேவி மகாலட்சுமி நமோஸ்துதே என்று அந்த பத்மாவதி தாயாரை இதோ நாம் ஸ்ரீ வெங்கடேஸ்வர பக்தி தொலைக்காட்சியின் மூலம் சேவித்து கொண்டிருக்கிறோம். அந்த பத்மாவதி தாயாரை பொதுவாக அனைத்து பெருமாள் கோவில்களிலும் மூலவர் சந்நிதிக்கு அருகில் தாயாருக்கு தனியாக ஒரு சன்னதி இருக்கும். அப்படி தாயார் எப்போதுமே
பெருமாளை பார்த்தபடியே அமர்ந்திருப்பார் என சொல்லுவார்கள். ஆனால் பூலோக வைகுண்டம் என்றும் ஸ்ரீனிவாச பெருமாள் நித்திய வாசம் செய்யும் தலம் என்றும் பக்தர்களால் போற்றப்படும் திருமலை திருப்பதியில் மட்டும் தாயாருக்கு சன்னதியே கிடையாதாம். திருமலையில் மூலவராக வெங்கடேச பெருமாள் காட்சி தருகிறார். வெளியே உள்ள பிரகாரத்தில் ஸ்ரீனிவாச பெருமாளின் தாயாராக சொல்லப்படும் ज्ञानं विज्ञानं प्रज्ञानं जानदभिजानत् संकल्पमानं प्रकल्पमानमुपकल्पमानमुपक्लृप्तं क्लृप्तां श्रेयोमसीय आयत्सम्भूतं भूतं चित्रकेतुः प्रभानाभान् सम्भान् ज्योतिष्माग्यस्तेजस्वानाथभग्यस्तपन्नभितपन्न रोचनो रोचमान शोभन शोभमान कल्याणः
सोमस्य केतवो विरश्मयो जनां अणो भ्राजन्तो अग्नयो यथा उपयामगृहीतोऽसि सूर्यः यत्त्वां भ्राजयेषते योनिः सूर्यः यत्त्वा भ्राजे सूर्यभ्राजस्वं भ्राजस्वाग्नस्त्वं देवेष्वसि भ्राजस्वानहं मानुष्येषु भूयसम् उदुत्यञ्जातवेदसं देवं वाहन्ति केतवः ऋषे विश्वाय सूर्यम् उपयामगृहीतोऽसि सूर्यः यत्त्वा भ्राजयेषते योनिः सूर्यः यत्त्वा भ्राजे सूर्यभ्राजस्वं भ्राजस्वाग्नस्त्वं देवेष्वसि भ्राजस्वानहं मानुष्येषु भूयसम् चित्रं देवानामुदगादनेः कञ्चक्षुर्षु मित्रस्य वरुणस्य अग्नेः आप्राद्यावा पृथिवी अन्तरिक्षज्ञसूर्य आत्मा जगतस्तस्तुषश्च उपयामगृहीतोऽसि सूर्यः यत्त्वा भ्राजयेषते योनिः सूर्यः यत्त्वा भ्राजे सूर्यभ्राजस्वं भ्राजस्वाग्नस्त्वं देवेष्वसि भ्राजस्वानहं मानुष्येषु भूयसम् विना इन्द्रमृधो जहिनी च यच्छावृतं युतः यो अस्मान् अभिदा सत्यधरङ्गमयतमः उपयामगृहीतोऽसीन्द्रायत्वा विमृध येषते योनिरिन्द्रायत्वा विमृधे ॐ पूर्णाहुतिमुत्तमां जहति सर्वं वै पूर्णाहुतिः सर्वमेवाप्नोति अथो इयं वै पूर्णाहुतिः अस्यामेव प्रतिष्ठति ॐ नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णु प्रचोदयात् स्वाहा ॐ महादेव्यै च विद्महे विष्णुपत्न्यै च धीमहि तन्नो लक्ष्मी प्रचोदयात् स्वाहा జౌవనమురాయలకు పెట్టని కోట అతివ జౌవనమురాయలకు పెట్టని కోట పతివదన సుఖరాజ్య భారంబు నిలుప పతివదన సుఖరాజ్య భారంబు నిలుప అతివ జౌవనమురాయలకు పెట్టని కోట పతివదన సుఖరాజ్య భారంబు నిలుప పతివదన సుఖరాజ్య భారంబు నిలుప కాంతకను చూపు మేఘంబులో పలి మెరుగు కాంతుని మనంబు చీకటి పాపను కాంతకను చూపు మేఘంబులో పలి మెరుగు కాంతుని మనంబు చీకటి పాపను ఇంటి చక్కని వదన మిందు బింబము విభుని వంట కనుదోయి కలువల చొక్క చేయ ఇంటి చక్కని వదన మిందు బింబము విభుని
ननाथो ननाथः सदा वेङ्कटेशं स्मरामि स्मरामि हरे वेङ्कटेश प्रसीद प्रसीद प्रियं वेङ्कटेश प्रयच्छ प्रयच्छ